जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। लक्षणा प्रसंगे लक्षणा मूला व्यंजना विचारिता यत्र निश्चितं यत् लक्षणायाः प्रयोजनीभूतः अर्थः व्यंजनया एव ज्ञायते, प्रयोजनं व्यंजना विषयः भवति इति। एवं लक्षणामूलां व्यंजनां निरूप्य मम्मटः अभिधामूलां व्यंजनां निरूपयति। लाक्षणिक शब्दनिष्ठा व्यंजना लक्षणामूला उच्यते। एवं वाचक शब्दनिष्ठा व्यंजना अभिधामूला उच्यते। तत्र अभिधामूलायाः लक्षणं वर्तते अनेकार्थस्य शब्दस्य वाचकत्वे नियंत्रिते संयोगाद्यैः अवाच्यार्थ धीकृत व्यापृतिरंजनम्। अवाच्यः यः वर्तते अर्थः, वाच्य भिन्नः यः अर्थः, तस्य अर्थस्य धीकृत उपस्थितिकृत उपस्थिति कारकः व्यापारः व्यापृतिः व्यंजना उच्यते। वाच्यार्थ भिन्नार्थ विषयकः व्यापारः व्यंजना, अवाच्यार्थ धीकृत व्यापृतिः अंजनम अर्थात व्यंजनम व्यंजना वर्तते। एष व्यापारः वाचक शब्दे भवति। तत्र वाचक शब्दस्य वाचकत्वम् अर्थान्तराभिधायकत्वम् अथवा अभिधा व्यापारः तत्र यदा नियंत्रितः भवति। नाना कस्य शब्दस्य तर्हि उच्यते अनेकार्थस्य शब्दस्य। केचन शब्दाः अनेकार्थकाः भवन्ति, यथा हरिशब्दः विष्णोः, इन्द्रस्य, शुकस्य, सर्पस्य, सिंहस्य एवं एतादृशस्य अन्यस्यापि अर्थस्य वाचकः भवति। हरिशब्दस्य अभिधा अनेकेषु अर्थेषु वर्तते। तत्र हर्यादि रूपे अनेकार्थके शब्दे यत् अर्थान्तरस्य वाचकत्वं वर्तते, अर्थान्तर निरूपिता या अभिधा वर्तते, सा यदा संयोगादिभिः नियंत्रिता भवति, वाचकत्वं नियंत्रितं भवति, तदा वाच्य भिन्नस्य अर्थस्य बोधस्य हेतुः यः
अनेकार्थक शब्दगतः व्यापारः स व्यंजना उच्यते। अयम् अभिधामूलः व्यापारः अस्ति। अभिधामूलः व्यंजना व्यापारः वर्तते। तो अनेकः अर्थः यस्य तस्य अनेकार्थस्य शब्दस्य हर्यादिरूपस्य वाचकत्वे अर्थान्तरस्य बोधकत्वे अर्थान्तराभिधायकत्वे संयोगाद्यैः संयोग विप्रयोगादिभिः नियंत्रिते सति निवारिते सति अवाच्यार्थ धीकृत व्यापृतिः अंजनं भवति व्यंजनं भवति इति कारिकायाः अर्थः वर्तते। अत्र वाचकत्वस्य नियंत्रकाः संयोगाद्याः उक्ताः। तो संयोगाद्यैः इति पदेन आकांक्षा जन्यते यत् ते संयोगादयः के सन्ति ये अनेकार्थकस्य शब्दस्य वाचकत्वं नियमयन्ति। अनेकार्थेन शब्देन जायमानाम् अर्थान्तरस्य उपस्थितिं प्रतिबध्नन्ति। ते अन्यार्थोपस्थापन प्रतिबंधकाः संयोगाद्याः के सन्ति इति आकांक्षा जायते। ततः अग्रे उच्यते संयोगादयः इमे सन्ति। संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिंगम शब्दस्यान्यस्य सन्निधिः सामर्थ्यमौचिती देशः कालो व्यक्तिः स्वरादयः शब्दार्थस्यानवच्छेदे विशेषस्मृति हेतवः इति। शब्दार्थस्य शब्दस्य अत्र शब्दस्य अर्थः वर्तते अनेकार्थकः यः शब्दः। तस्य अनेकार्थकस्य शब्दस्य अर्थस्य एकस्य अर्थस्य अनवच्छेदे सति अनिश्चये सति विशेषस्य अर्थस्य स्मृतेः उपस्थितेः हेतवः एते संयोगादयः भवन्ति इति भर्तृहरिणा वाचकत्वनियामकाः संयोगादयः अत्र गणिताः सन्ति। अत्र अनेकार्थक शब्द विषये अनेकानि मतानि सन्ति। यदा संयोगादिभिः अनेकार्थस्य शब्दस्य अभिधा नियम्यते तदा तु प्रस्तुतस्य अर्थस्य उपस्थितिः अभिधया भवति, किन्तु अर्थान्तरस्य उपस्थितिः अभिधया भवितुं नार्हति। अतः अर्थान्तरस्य उपस्थितिः व्यंजनया स्वीक्रियते। वाच्य भिन्नस्य अर्थस्य उपस्थितिः व्यंजना जन्या भवति इति मम्मटस्य अभिप्रायः वर्तते। अन्ये वदन्ति यत् नहि यभिधयैव सर्वे अर्थाः उपस्थाप्यन्ते। तत्र उपस्थितेषु अर्थेषु तात्पर्य संदेहः जायते वक्तरि श्रोतरि कि अत्र यदि सैन्धव पदम उच्चारितं तर्हि सैन्धव पदेन मम वक्तुः बुद्धौ
अर्थद्वयम् उपस्थितं तत्र वक्तुः तात्पर्यं लवणविशेषे वर्तते अथवा अश्वविशेषे वर्तते, तत्र उपस्थितिस्तु अभिधया एव द्वयोः अर्थयोः भवति, किन्तु तात्पर्यनिर्णयः संयोगादिभिः विधीयते। अतः संयोगादयः तात्पर्यनिर्णयस्य हेतवः सन्ति, न तु अर्थान्तरस्य उपस्थितेः तत्र हेतवः भवन्ति। एवं शब्दार्थस्य उपस्थितस्य सर्वस्य नानार्थक शब्दार्थस्य अनवच्छेदे सति तात्पर्य संदेहे सति विशेषस्य अर्थस्य स्मृतेः, अत्र स्मृति शब्दस्य अर्थः तात्पर्य निर्णयः, तो विशेषे अर्थे तात्पर्यस्य निर्णयस्य हेतवः इति भवन्ति इति अन्येषां मतं तत्र वर्तते। प्रकरणादि सत्वेपि संयोगादीनां सत्वेपि अभिधायाः नियन्त्रणम् अनुभव सिद्धं नास्ति। अतः प्रस्तुतस्य अप्रस्तुतस्य च अर्थस्य उपस्थिति अभिधया एव भवति, किन्तु तात्पर्य निर्णायकाः एते भवन्ति इति अन्येषां मतं वर्तते। किन्तु अत्र काव्यप्रकाशकार मते नियमिता अभिधा अर्थान्तरबोधाय अलम नास्ति। अतः एते संयोगादयः अर्थान्तरस्य उपस्थितेः स्मृतेः हेतवः भवन्ति। अर्थात् नानार्थकस्थले वाच्यभिन्नस्य अर्थस्य उपस्थितौ संयोगादयः सहकारिणः भवन्ति। संयोगादिभिः हि नानार्थक शब्दस्य अर्थान्तराभिधायकत्वम् अर्थान्तरबोधकत्वं नियमितं भवति। एवं अवाच्यस्य अर्थस्य उपस्थितिकृत व्यापृतिः अंजनं वर्तते। तत्र वाचकत्वनियामकाः ये संयोगादयः तेषाम् उदाहरणानि काव्यप्रकाशे प्रदर्श्यन्ते। तत्र पूर्वं वर्तते संयोगः। संयोग शब्दस्य अत्र अर्थः वर्तते नानार्थक शब्दस्य एकस्मिन्नेव अर्थे प्रसिद्धः संबंधः। यथा हरि शब्दस्य विष्णुः अपि अर्थः वर्तते, इंद्रः अपि अर्थः वर्तते, एवं अन्येपि अर्थाः भवन्ति। किन्तु यदा सशंखचक्रः हरिः इति उच्यते तर्हि सशंखचक्र इति पदेन हरिपदार्थे शंखचक्र संबंधः बोध्यते। तो अतः शंखचक्र संबंधः प्रसिद्धः वर्तते विष्णौ एव न तु इंद्रे। अतः प्रसिद्धेन शंखचक्र संबंधेन हरि शब्दस्य अभिधा अत्र विष्णौ एव नियम्यते। हरि शब्दस्य इंद्रादि रूपार्थवाचकत्वम् अत्र नियमितं भवति, वाचकत्वं निषिद्धं भवति।
अप्रस्तुतार्थ बोधकत्वं निषिद्धं भवति। अपरार्थोपस्थापन प्रतिबंधः अत्र संघचक्र संबंधेन विधीयते। एवं नानार्थक शब्दस्य अनेकेषु अर्थेषु एकस्मिन्नेव अर्थे प्रसिद्धः यः सम्बन्धः स वर्तते संयोगः। प्रसिद्ध इति कथनेन यदि कदाचित् इन्द्रः अपि शङ्खं धारयति धृतवान् वा भवेत्, चक्रं धृतवान् भवेत्, तदापि तत्र शङ्खचक्र संबंधः तु अस्ति, किन्तु स प्रसिद्धः नास्ति। अतः सशङ्खचक्रो हरिः इत्यत्र शङ्खचक्र प्रसिद्ध संबंधेन हरिशब्दस्य अभिधा तत्र नियमिता भवति। एवं अभिधया अत्र हरिशब्देन विष्णुरूपः अर्थः उपस्थाप्यते। तदनन्तरं वर्तते विप्रयोगः। तस्य प्रसिद्धस्य संबंधस्य विच्छेदः एव अत्र विप्रयोग पदार्थः अस्ति। अतः शङ्खचक्रस्य संबंधस्य विच्छेदः यत्र उच्यते तेन विच्छेदेनापि विप्रयोगेनापि नानार्थक शब्दस्य अभिधा नियमिता भवति। यतो हि प्रसिद्ध संबंधस्य विच्छेदः तत्रैव उच्यते यत्र पूर्वं प्रसिद्ध संबंधस्य सत्ता संभवति। अतः अशंखचक्रो हरिः शंखचक्ररहितः हरिः इति कथनेनापि शंखचक्रयोः प्रसिद्धः यः संबंधः वर्तते तस्य विच्छेदेन विभागेन अत्र हरिशब्दस्य अभिधा नियमिता भवति। एवं हरिपदनिष्ठया अभिधया वाचकत्वेन वा विष्णुः एव अर्थः उपस्थाप्यते। अतः संयोगेन वाचकत्वस्य नियन्त्रणं विप्रयोगेन च वाचकत्वस्य नियन्त्रणम् अस्ति। तृतीयं नियामकं वर्तते साहचर्यम्। साहचर्यं नाम एक देश कालावस्थायित्वं साहचर्यम्। तत्र रामलक्ष्मणौ इति उदाहरणं प्रदत्तम् अस्ति। अत्र रामशब्दः नानार्थकः वर्तते। तस्य संकेतः हि बलरामे, परशुरामे, दाशरथी रामे च वर्तते, किन्तु लक्ष्मणस्य साहचर्येण अत्र रामपदस्य अभिधा नियम्यते। अत्र रामपदं बलरामं परशुरामं च न उपस्थापयति। अतः बलराम परशुराम रूपार्थान्तराभिधायकत्वम् अत्र साहचर्येण नियमितं भवति। अतः रामशब्देन अत्र अभिधया दाशरथिरामस्य उपस्थितिः भवति। लक्ष्मणस्य एक देशकालावस्थायित्वं दाशरथिना एव रामेण आसीत्, न तु परशुरामेण नापि च बलरामेण। यद्यपि परशुरामेण
सहापि तस्य लक्ष्मणस्य संवादः जातः। यस्मिन् काले परशुरामः आसीत् तस्मिन्नेव काले लक्ष्मणोऽपि आसीत्। तथापि एकदेशकालावस्थायित्वं परशुरामेण सह प्रसिद्धं नास्ति। अतः एकदेशकालसामानाधिकरण्यं प्रसिद्धं सामानाधिकरण्यम् अत्र साहचर्यपदेन ग्रहीतुं शक्यते। अथवा एकस्मिन् कार्ये परस्परापेक्षित्वम् अपि साहचर्यम्। तो रावणवधादौ कार्ये लक्ष्मणस्य साहचर्यं दासर्थिना एव रामेण आसीत्। अतः लक्ष्मणसाहचर्येण रामपदस्य अभिधा यत्र नियम्यते एतस्य उदाहरणं रामलक्ष्मणौ इति। तो रामलक्ष्मणाविति दाशरथौ एवं रामार्जुनगतिस्तयोः। अत्र कौचन द्वौ तथाविधौ पुरुषौ स्तः यौ परस्पर विरोधिनौ स्तः। अतः तौ विरोधिनौ पुरुषौ उद्दिश्य केनचित् उक्तं यत् तयोः विरोधिनोः पुरुषयोः रामार्जुनगतिः अस्ति। रामार्जुनयोः गतिः इव आचरणमिव गतिः आचरणं वर्तते। अत्र प्रकरणेन विरोधस्य प्रतीतिः भवति। तेन विरोधेन अत्र रामशब्दस्य अभिधा परशुरामे नियम्यते। अर्जुनशब्दस्य अभिधा सहस्रार्जुने नियम्यते। रामशब्दः नानार्थकः, अर्जुनशब्दोऽपि नानार्थकः। यतो हि अयं सहस्रार्जुनस्य बोधकः, कुन्तीपुत्रस्य अर्जुनस्य बोधकः, एवं अर्जुनवृक्षस्यापि वृक्षविशेषस्यापि बोधकः वर्तते, वाचकः वर्तते। अतः अत्र तयोः इति कथनेन विरोधः यः व्यक्तः प्रकरणेन तेन विरोधेन शक्तेः नियमनस्य अधिकरणं यः वर्तते रामः, एवं यः वर्तते अर्जुनशब्दः रामशब्दः, तत्र रामशब्दस्य अभिधा नियम्यते सहस्रार्जुने, रामशब्दस्य अभिधा नियम्यते परशुरामे, अर्जुनशब्दस्य अभिधा च नियम्यते सहस्रार्जुने। परशुरामस्य हि सहस्रार्जुनेन सह विरोधः आसीत्। अतएव विरोधिता अस्ति। अत्र विरोधः तत् प्रसिद्धं वैरं वर्तते। प्रसिद्धं वैरं बध्यघातक भावः अथवा सहानवस्थानम् अपि विरोधः भवति। यथा छायातपौ इत्यत्र छायाशब्देन अनातपस्थानं गृह्यते, आतपशब्देन तत्र आतपः गृह्यते। तो आतपस्य तत्र आतपाभावेन सह विरोधः अस्ति। एक तत्र सहानवस्थानं वर्तते। आतपः आतपाभावश्च सह एव स्थातुं न शक्नुतः। अतः विरोधिता शब्दस्य अर्थः वर्तते बध्यघातक भावः, सहानवस्थानं, प्रसिद्धं वैरं, तेनापि वाचकत्वस्य नियन्त्रणं भवति। अग्रिमः वर्तते अर्थः। अर्थशब्देन अत्र प्रयोजनं ग्राह्यम्। प्रयोजनेन तत्र
अभिधायाः नियमनं भवति यथा स्थाणुं भज भवच्छिदे। भवच्छेदः मोक्षः वर्तते, अतः भवच्छेदरूपफलाय स्थाणुं भज इति उक्ते स्थाणुपदः नानार्थकः वर्तते, तस्य स्तम्भः अपि अर्थः, एवं च स्थाणुशब्दस्य शिवः अपि अर्थः वर्तते। तत्र भवच्छेद जनकं भजनं शिवे एव संभवति। भवच्छेदजनक भजनकर्मत्वं शिवे एव संभवति, न तु स्तंभे काष्ठे शुष्के संभवति। अतः अत्र भवच्छेद रूप प्रयोजनेन अर्थेन स्थाणुशब्दस्य अभिधा हरे नियम्यते इति। हरे तदेव उक्तं कि स्थाणुं भज भवच्छिदे इति हरे। इत्थं प्रयोजनवशादपि अभिधायाः वाचकत्वस्य वा नियमनं भवति। पुनः प्रकरणेन नियमनं भवति। तो प्रकरणं नाम किं? प्रकरणम् उच्यते वक्त्री श्रोत्री बुद्धिस्थता। यस्मिन् यः अर्थः वक्तुः बुद्धौ श्रोतुश्च बुद्धौ उपस्थितः भवति, सोऽर्थः प्रस्तुतः उच्यते, प्राकरणिकः उच्यते। किंतु वक्तुः श्रोतुश्च बुद्धेः विषयता या वर्तते, सा बुद्धि विषयता एव प्रकरणम् उच्यते, प्रस्तावः अपि कथ्यते। यथा राजधानी रूपः, यथा सर्वं जानाति देवः, अत्र वक्ता अपि जानाति। वक्तुः बुद्धौ राजा एव उपस्थितः भवति, एवं यः राजा वर्तते सः राजा अपि जानाति यत् अयं मां कथयति। तो देवः सर्वं जानाति। अत्र देव शब्दः नानार्थकः। अतः देव शब्देन सर्वे अर्थाः, अनेके अर्थाः, देवतादिरूपाः अर्थाः उपस्थिताः भवन्ति। तत्र अत्र युष्मदर्थः यः वर्तते, भवान् रूपः यः अर्थः वर्तते, भवान् इति, सोऽर्थः राजरूपः अर्थः वस्तुतः। श्रोतुः राज्ञस्य, वक्तुः च बुद्धौ उपस्थितः वर्तते। अतः अत्र युष्मदर्थे अर्थात् त्वं सर्वं जानासि इत्यर्थः, भवान् सर्वं जानाति इत्यर्थः भवति। तो वक्त्री श्रोत्री बुद्धि विषयता प्रकरणं वर्तते। अत्र युष्मदर्थः यः वर्तते स वक्तुः अपि बुद्धेः विषयः वर्तते, एवं श्रोतुः अपि बुद्धेः विषयः भवति। अतः अर्थनिष्ठः वक्त्री श्रोत्री बुद्धि विषयता एव प्रकरणं भवति। तो प्रकरणेन यत्र देव शब्दस्य युष्मदर्थे वाचकत्वं नियमितं भवति। सर्वं जानाति देवः इति युष्मदर्थे। पुनः लिंगम वर्तते। तो नानार्थक शब्दस्य एकस्मिन्नेव अर्थे यत् संबध्यते तद वस्तु, अर्थात यह अर्थ संबध्यते स एवार्थः अत्र लिंगपदेन
उच्यते। यथा कुपितो मकरध्वजः, अत्र मकरध्वज शब्दः नानार्थकः, तस्य अर्थः हि वर्तते समुद्रः एवं च कामः। तत्र मकरध्वज शब्दस्य यौ द्वौ अर्थौ, तत्रैव कुपितः इति पदेन बोध्यस्य कोपस्य समन्वयः संभवति। कूपसम्बन्धः मकरध्वज शब्दस्य कामरूपे एव अर्थे संगच्छते। समुद्रस्य अचेतनत्वेन तत्र कोपस्य सम्बन्धः नास्ति। अतः कोपः एव यः कुपितपदेन बोध्यः वर्तते, स कोपः एव लिंगम अत्र वर्तते। तो नानार्थक शब्दस्य एकस्मिन्नेव अर्थे यद् भवति, एकस्मिन्नेव अर्थे यस्य सम्बन्धः भवति, अन्यस्मिन् अर्थे सम्बन्धः न भवति, स एव अर्थः तदेव वस्तु लिंगम उच्यते। अत्र कोपरूपेण लिंगेन मकरध्वज शब्दस्य वाचकत्वं कामे नियम्यते। कुपितो मकरध्वजः इति कामे। एवं अग्रे वर्तते अन्यस्य शब्दस्य सन्निधिः। अन्यस्य शब्दस्य सम्बन्धेनापि नानार्थक शब्दस्य अभिधा नियम्यते। तत्र उदाहरणं दीयते देवस्य पुराराते। अत्र पुराराति पदं यदस्ति तत् शिवस्य बोधकं वर्तते। अतः पुराराति शब्दस्य सन्निधिना देव शब्दस्य अभिधा तत्र देवता रूपे अर्थे नियम्यते। एवं अपि वक्तुं शक्यते यत् देवपद सन्निधिना अत्र पुराराति पदस्य अभिधा शिवे नियम्यते, न तु पुरस्य यः अरातिः शत्रुः भवति तस्मिन् अभिधा संगच्छते। तो पुराराति पदम यत् अन्यत् पदम वर्तते, यस्य शब्दस्य वाचकत्वं नियमनीयं भवति, तद् भिन्नः यः कश्चन शब्दः तस्य सन्निधिना अभिधायाः अत्र नियमनं भवति। तो देवस्य पुराराते इति मम्मटः वदति, पुराराति इति पदस्य सन्निधिना देव शब्दस्य अभिधा नियम्यते, अथवा देव शब्दस्य सन्निधिना पुरारातिः इति शब्दस्य अभिधा संभव नियम्यते। मम्मटः अत्र मन्ये पुराराति शब्दस्य अभिधां संभव स्वीकरोति। एवं तत्र अग्रिमः वर्तते सामर्थ्यं। तत्र सामर्थ्यं कारणता उच्यते। कारणता एव सामर्थ्यं। तद्वशात् अभिधायाः नियमनं भवति। यथा उच्यते मधुना मत्तः कोकिलः इति वसन्ते। मधु शब्दः अत्र नानार्थकः। मधु शब्दः हि वसन्तस्य, मद्यस्य एवं च माक्षिकस्यापि बोधकः अस्ति, अतः नानार्थकः अयं भवति। तस्मात् किन्तु कोकिलमादन सामर्थ्यं, कोकिलमादन कोकिलमद जनकता, कोकिलमद कारणता वसन्ते एव संभवति।
अतः कोकिलमद कारणतार रूपेण सामर्थ्येन मधुशब्दस्य अभिधा वसन्ते नियम्यते। मधुशब्दस्य एते यावन्तः अर्थाः मद्यादयः सन्ति तेषु अर्थेषु कोकिलमद जनकता कोकिलमद कारणतः वसन्ते एव संभवति। अतः अत्र मधुपदस्य अभिधा वसन्ते नियम्यते अन्यार्थबोधनं प्रतिबध्यते च। औचिति एवं औचित्यापि वाचकत्वस्य तत्र नियन्त्रणं भवति। औचिति नाम यत्र योग्यता तपातु वो दयिता मुखम इति। दयितानां वा प्रियाणां वा मुखं पातु रक्षतु वह युष्मान् कामिनः रक्षतु इति तात्पर्यं वर्तते अस्य वाक्यस्य। कश्चित् कामयते यत् कामिनः युष्मान् स्वस्वप्रियतमानां मुखं पातु रक्षतु। अत्र मुखशब्दः नानार्थकः वर्तते। मुखशब्दस्य अर्थः आननं वदनम् अपि भवति। एवं मुखशब्दस्य अर्थः प्रारम्भः अपि भवति। मुखशब्दस्य अर्थः सामुख्यं भवति। सामुख्यम् अर्थात् अनुकूलता भवति। तत्र कामिजनानां कामातत्राणे योग्यता अनुकूलतायामेव भवति, सामुख्ये एव भवति। अतः त्राणयोग्यतया अत्र मुखशब्दस्य अभिधा सामुख्ये नियम्यते। केवलं परस्परमुखसंयोजनेनापि कामात्राणं न भवति, यतो हि कलहकरणेपि द्वयोः मुखम् अभितः संभवति, सम्मुखे भवति, किन्तु अनुकूलता एव अत्र अर्थः मुखशब्दस्य अस्ति, यत्र अनुकूलता रूपे अर्थे कामत्राणयोग्यता भवति। अतः पातु वो दयिता मुखम् इति सामुख्ये। एवं अग्रिमः वर्तते देशः। देशवशात् स्थानविशेषवशात् अपि अभिधायाः वाचकत्वस्य वा नियमनं भवति। भात्यत्र परमेश्वरः। परमेश्वर शब्दः राजविशेषेऽपि प्रयुज्यते। एवं परमेश्वर शब्दः परमात्मनि अपि प्रयुज्यते। अतः यत्र यदि उच्यते अत्र परमेश्वरः भाति, तो यदि राजधानी रूपे देशे अत्र इति उच्यते, अत्र पदेन राजधानी रूपः अर्थः विवक्षितः भवति, तर्हि अत्र पदेन बोध्यात् राजधानी रूपात् देशात् अत्र परमेश्वरस्य वाचकत्वं राजनी नियम्यते। परमात्मनि न। परमात्मबोधने देशकीर्तनस्य आवश्यकता नास्ति, यतो हि परमात्मा तु सर्वत्र व्यापकः वर्तते। अतः तत्र न वक्तुं शक्यते यत् अत्र परमात्मा अस्ति तत्र नास्ति इति। तो भात्यत्र परमेश्वरः इति राजधानी रूपात् देशात् राजनी परमेश्वर शब्दस्य वाचकत्वं नियमितं भवति। इत्थं कालात् कालविशेषादपि नियन्त्रणं भवति। चित्रभानुर्विभाति दिने
दिने चित्रभानुः भाति। चित्रभानुः शब्दः अग्नेः सूर्यस्य च वाचकत्वेन नानार्थकः, किन्तु दिनरूपकालस्य सम्बन्धः यदि यत्र प्रतिपाद्यते तर्हि अत्र दिनरूप संबंधेन दिनरूप काल विशेष संबंधेन चित्रभानुपदस्य अभिधा सूर्ये एवं चित्रभानु रात्रौ भाति इति रात्रि रूप काल विशेषस्य संबंधेन चित्रभानु शब्दस्य अभिधा अग्नौ च नियम्यते। चित्रभानुर्विभाति इति दिने रवौ वाचकत्वस्य नियन्त्रणं, रात्रौ तु वह्नौ इति नियमनम्। व्यक्तिः अत्र व्यक्तिपदेन लिंगम् उच्यते। तल्लिंगं स्त्रीत्व पुंस्त्व नपुंसकत्व रूपं लिंगम् अत्र व्यक्तिपदेन गृहीतं भवति। यथा मित्रं भाति। मित्र इति शब्दः सुहृदि अपि प्रयुज्यते, एवं च सूर्येऽपि मित्र इति शब्दः प्रयुज्यते। यदि नपुंसकत्व विशिष्टः मित्र शब्दः प्रयुज्यते तर्हि नपुंसकत्व रूपेण लिंगेन अर्थात नपुंसकत्व व्यक्त्या मित्र शब्दस्य वाचकत्वं सुहृदि नियम्यते। यदा तु मित्रो भाति इति उच्यते तब पुंस्त्व विशिष्टः यत्र मित्र शब्दः उपात्तः, अतः पुंस्त्व रूपया व्यक्त्या लिंगेन मित्र शब्दस्य वाचकत्वं सूर्ये नियम्यते। अतः मित्रं भाति इति सुहृदि, मित्रो भाति इति रवौ इति उक्तम्। एवं पुनः अन्येपि नियामकाः सन्ति। तत्र स्वरादयः। तत्र स्वरः स्वरशब्देन अत्र वेदे प्रसिद्धाः उदात्त रूपाः अनुदात्त रूपाः स्वरित रूपाश्च स्वराः ग्राह्याः। तो उदात्तादि रूपेण स्वरेणापि नानार्थकस्य शब्दस्य वाचकत्वं नियम्यते, किन्तु स्वरेण वाचकत्व नियन्त्रणं वेदे एव भवति, काव्ये तु न भवति। काव्ये उदात्तादयः स्वराः शृंगारादि व्यंग्य व्यंजकास्तु भवन्ति, किन्तु ते नानार्थक शब्दस्य एकार्थ निर्णायकाः न भवन्ति, अभिधा नियामकाः न भवन्ति। यदि हि स्वरस्यापि अभिधा नियामकता स्वीक्रियेत तर्हि श्लेषालंकारः यः भवति तत्रापि सभंगश्लेषः भवति। तत्र सभंगश्लेषे शब्दः अर्थान्तरकरणे भिन्नः भवति। अतः तत्रापि स्वर विशेषेण एकस्यैव अर्थस्य यदि निर्णयः भवेत् तर्हि तत्र श्लेषालंकारस्य स्वीकारः कर्तुं न शक्यते। अतः श्लेषालंकार खंडन कारणात् श्लेषालंकारस्य अपहारात् काव्ये स्वरेण नानार्थक शब्दस्य वाचकत्व नियंत्रणं न स्वीक्रियते, किन्तु वेदे एव तदेव उच्यते। इंद्रः इंद्रशत्रुः इत्यादौ वेदे एव न काव्ये स्वरः विशेष प्रतीतिकृत। काव्ये स्वरः नानार्थक शब्दस्य
एकस्य अर्थविशेषस्य प्रतीतिकृत उपस्थितिजनकः न भवति, उपस्थितौ सहायकः न भवति, किन्तु वेदे एव भवति। तत्र इंद्रशत्रु शब्दस्य अनेकार्थकता प्रतिपादिता वर्तते। यथा त्वष्टा नामकः कश्चन ऋषिः स्वपुत्रस्य हन्तारं, स्वपुत्रस्य विश्वरूपस्य हन्तारं इंद्रं हन्तुम् एकं पुत्रं वाञ्छति, स यज्ञं करोति, तेन मन्त्रः ऊहितः इंद्रशत्रुर्विवर्धस्व इति। तत्र इंद्रशत्रु शब्दे द्विधा समासः संभवति। तत्र बहुव्रीहि भवति। इंद्रः शत्रुः यस्य स इंद्रशत्रुः, एवं इंद्रस्य शत्रुः इंद्रशत्रुः। तर्हि द्विधा अर्थः भवति। एतादृशः पुत्रः हवनकुण्डात् उत्पन्नः भवेत्, यः इंद्रस्य शत्रुः भवेत्, इंद्रस्य हन्ता भवेत्, सातयिता भवेत्। पुनश्च एतादृशः पुत्रः भवेत् यः यस्य इंद्रः एव हन्ता भवेत्, अर्थात् स पुत्रः इंद्रेणैव हतः मारितः भवेत् इति द्विधा अर्थः तत्र जायते। अत्र शत्रु शब्दः यौगिकः वर्तते, तदैव अर्थभेदः संभवति। तो शत्रु शब्दस्य अर्थः वर्तते शातयिता, हन्ता इत्यर्थः। तो इंद्रः हन्ता यस्य स इंद्रशत्रुः, एवं इंद्रस्य हन्ताजः स इंद्रशत्रुः इति द्विविधस्य अर्थस्य बोधकत्वेन इंद्रशत्रु शब्दः नानार्थकः वर्तते, अनेकार्थकः वर्तते। अत्र एकस्य अर्थस्य निर्णयः स्वरेण भवति। यदि बहुव्रीहि समासः क्रियते इंद्रः सातयिता यस्य इति, तर्हि बहुव्रीहौ पूर्वं यत् पदं भवति तस्यैव स्वरस्य प्रकृतिभावः भवति। बहुव्रीहौ प्रकृत्या पूर्वपदं भवति। अतः इंद्र शब्दः नित प्रत्ययान्तः वर्तते। अतः इन नित्यादिर्नित्यम् इति सूत्रेण इकारः यत्र उदात्तः भवति। तर्हि इंद्रशत्रुः अत्र इकारः यदि उदात्तः क्रियते, इकारे उदात्तत्वं स्वीक्रियते, तदा इंद्रशत्रु शब्दस्य अर्थः भविष्यति इंद्र हंत्रिकः। इंद्रः एव हन्ता वर्तते यस्य स इंद्रहंत्रिकः पुरुषः। एवं किंतु इंद्रस्य हन्ता इति यदा षष्ठी तत्पुरुषः समासः क्रियते, तदा तु समासस्य इति सूत्रेण उत्तरपदं यद् भवति तत् उदात्तं भवति। तर्हि इंद्रशत्रु इत्यत्र उत्तरपदं यत् शत्रुपदं वर्तते तत्र उकारः एव उदात्तः भवति, तत्रैव उदात्तता संभवति। तो यदा उकारे उदात्तत्वं मन्यते तर्हि अर्थः भवति इंद्रशत्रु शब्दस्य स पुरुषः यः इंद्रस्य हन्ता भवेत्। यदा तु इकारः उदात्तः क्रियते, पूर्वपदं यत् इंद्र शब्दः वर्तते यः, तस्य इकारः यदि उदात्तः क्रियते तर्हि भवति कि स पुरुषः यम् इंद्रः एव हन्यात् इति। किंतु
त्वष्ट्रा तत्र ईकारः एव उद्दातः कृतः येन हवनकुण्डात् पुत्रः राक्षसः उत्पन्नः वृत्रासुरः, किन्तु वृत्रासुरः एव इन्द्रेण तत्र हतः इति आख्यानं प्रसिद्धं वर्तते। प्रस्तुते तु एतदेव कथनीयं यत् वेदे स्वरविशेषेण अनेकार्थस्य शब्दस्य वाचकत्वं नियमितं भवति। अतः स्वरादयः इति उक्तम्। अत्र स्वरादयः इत्यत्र आदिपदं प्रयुक्तं। तेन आदिपदेन किं ग्राह्यं तर्हि उच्यते आदिग्रहणात् इत्यादौ अभिनयादयः। अभिनयादयः अपि आदिपदेन गृह्यन्ते। अभिनयवशादपि तत्र अनेकार्थस्य शब्दस्य अभिधायाः नियमनं भवति। त आदिग्रहणात् तत्र प्राकृतपद्यम् उच्यते येदः मेतत्थणीया इत्यादि। तत्र छाया वर्तते, प्राकृतच्छाया भवति एतन्मात्रस्तनिका। एतन्मात्रस्तनिका एतन्मात्रै दिवसैः एतन्मात्रा एतन् अत्र प्राकृतच्छाया तत्र दत्ता वर्तते। एतावन्मात्रस्तनिका एतावन्मात्रस्तनिका एतावन्मात्राभ्याम् अक्षिपद्माभ्याम् एतावन्मात्रावस्था एतावन्मात्रैः दिवसैः इति वर्तते। एतावत् इति शब्दः बुद्धिस्थ परामर्शकः भवति, बुद्धिस्थस्य बोधकः भवति। तो एतावत् शब्दस्य प्रकरणवशात् अनेके अर्थाः भवन्ति। एतावत् शब्दः नानार्थकः वर्तते, किन्तु यदा एतावन्मात्रस्तनिका इत्यत्र स्तने एतावत् शब्दस्य प्रयोगः क्रियते तर्हि वक्त्रा तत्र अभिनयः क्रियते। आमलकाकारं मुकुलाकारं वा स हस्तं करोति तर्हि एतावत् इति पदस्य अभिधा या अस्ति सा मुकुलाकारे आमलकाकारे वा नियमिता भवति। कि एतावन्मात्रस्तनिका अर्थात् आमलकाकारस्तनी एता नायिका वर्तते। एवं एतावन्मात्राभ्याम् अक्षिपद्माभ्याम् अत्र कमलस्य दलं यत् वर्तते तस्य अभिनयः वक्त्रा कृतः कि कमलदलाकारं वर्तते नयनम्। एवं नेत्रस्य प्रदर्शने वक्ता पद्मदलस्य आकारं प्रदर्शयति, पद्मदलम् अभिनयेन प्रदर्शयति। अतः अभिनयेन अत्र पद्माकारत्वं नेत्रे प्रतीयते। एवं एतावन्मात्रावस्था तत्र हस्तेन अभिनयः क्रियते कि एतावती उच्चता वर्तते, एतावती पुष्टिः वर्तते। एवं अत्र एतावती अवस्था अस्याः वर्तते। एतावत् शब्दस्य अर्थः तत्र उच्चतादिरूपे पुष्ट्यादिरूपे अर्थे नियमिता भवति अभिधा।
अभिनयेन अभिनयवशात् एवं एतावन्मात्रैः दिवसैः अत्र अङ्गुल्याभिनयः क्रियते यत् एतावन्मात्रैः दिवसैः त्रिभिः दिवसैः अथवा चतुर्भिः दिवसैः इत्यादि एवं अङ्गुल्यभिनयेन एतावत् शब्दस्य अभिधा अत्र त्रित्वे चतुष्ट्वे वा नियमिता भवति एवं अभिनयवशादपि चेष्टावशादपि अभिनयवशादपि तत्र अभिधायाः नियमनं भवति। त इत्यादौ अभिनयादयः इति उक्तं। वृत्तौऽपि अभिनयादयः इत्यत्र आदिप्रदं प्रयुक्तं। तेन आदिपदेन अपदेशः गृह्यते। अपदेशः उच्यते वक्षस्थलादौ हस्तं विन्यस्य अभिमतस्य अर्थस्य बोधनं। तत्र यथा कुमारसम्भवे उक्तं वर्तते, ब्रह्मा देवान् प्रति कथयति, इतः स दैत्यः प्राप्तश्रीः नेतैवार्हति क्षयं विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इति। तो इतः अस्मात् स दैत्यः तारकासुरः श्रियं प्राप्तवान्। तो इतः शब्दस्य अनेके अर्था भवितुम् अर्हन्ति। तो इतः शब्दः अनेकार्थः वर्तते, किन्तु ब्रह्मा स्वहस्तं स्वहृदये निधाय वदति कि इतः। अनेन इतः पदस्य अर्थः यत्र ब्रह्मणः मत इत्यर्थे नियमितः भवति। अत्र अभिनयः नास्ति। अभिनयः भवति अन्यस्य अवस्थायाः अनुकरणं। तत्र अभिनयः यः वर्तते एतावन्मात्रस्तनिका इत्यादौ तु तत्र अन्यस्य अर्थस्य अभिनयः वर्तते। यथा आमलकं भवति, आमलकफलं, तस्य अनुकरणं हस्ताभ्यां तत्र कृतं। तो अभिनयः भवति अन्यस्य अनुकरणं, किन्तु अपदेशः यः वर्तते स तु चेष्टाविशेषः वर्तते। स चेष्टाविशेषः कस्यचित् अनुकरणं नास्ति। अत्र ब्रह्मा स्वहस्तं वक्षसि स्थापयित्वा कथयति कि इतः अस्मात् स दैत्यः श्रियं प्राप्तवान्। अतः हृदयनिहितहस्तादिना अभिमतस्य सूचनम् अपदेशः उच्यते। अतः अपदेशेनापि अनेकार्थस्य शब्दस्य अभिधायाः नियमनं भवति।